ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु रक्ताद्यर्थकप्रकरणे भवामः। अस्य रक्ताद्यर्थकप्रकरणस्य तत्र अष्टादशः पाठः गतपाठः अस्माभिः पठितः। अस्मिन् अष्टादशे पाठे वयं तत्र सर्वादौ विषयो देशे इति सूत्रस्थं विचारं कृतवन्तः। तत्र विषयः नाम कः, अत्यन्तपरिशीलितत्वं तत्र विषयपदवाच्यत्वं भवति इति अस्माभिः ज्ञातम्। अपि च षष्ठ्यन्तात् अणादयः स्युः अत्यन्तपरिशीलिते अर्थे सचेद्देशः इति तस्य सूत्रस्य अर्थः अपि अस्माभिः दृष्टः। शिबिनां विषयः देशः शैबः इति उदाहरणं तत्र साधितं। प्रत्युदाहरणमपि दृष्टं, नाम देशः एव तत्र अत्यन्तपरिशीलितः स्यात्। देशः यदि नास्ति तर्हि तु अयं प्रत्ययः तत्र न भवति इति अपि पठितम्। अतः देवदत्तस्य विषयः अनुवाकः इत्यत्र तत्र अस्मिन् अर्थे नाम अनुवाकः तत्र अत्यन्तपरिशीलितः वर्तते। अतः कृत्वा एव तत्र एषः उक्तः प्रत्ययः न भवति इति। ततश्च तत्र सूत्रं पठितं राजन्यादिभ्यो वुञ्। तत्र राजन्यादिगणे पठिताः शब्दाः अपि दृष्टाः अस्माभिः। तेभ्यः वुञ् प्रत्ययः भवति। तदेव विषयो देशः इत्यस्मिन् अर्थे विषयो देशे इत्यस्मिन् अर्थे गम्यमाने। अतः तत्र राजन्यकः इति रूपं सिद्धं भवति। राजन्यानां विषयः देशः इत्यस्मिन् अर्थे नाम अत्यन्तं परिशीलितः देशः राजन्यकः इति। तदुत्तरम् अस्माभिः सूत्रं पठितं भौरिक्याद्यैषु कार्यादिभ्यो विधल्भक्तलौ इति। तेन सूत्रेण भौरिक्यादिगणे पठिताः ये शब्दाः तेभ्यः, ऐषु कार्यादिगणे पठिताः शब्दाः तेभ्यः यथासङ्ख्यं विधल्भक्तलौ प्रत्ययौ भवतः इति अस्माभिः अर्थः तस्य सूत्रस्य दृष्टः। तत्र क्रमशः उदाहरणानि। भौरिकीणां विषयः देशः भौरिकीविधं। भौलिकी द्वितीयम् उदाहरणं भौलिकीनां विषयः देशः अर्थात् अत्यन्तं परिचितः देशः भौलिकीविधम् इति पठितं। ततः परं तत्र सारसायनभक्तम् इति नाम सारसायनानां परिचयः तत्र विषयः देशः अर्थात् अत्यन्तं परिचितः देशः इत्यस्मिन् अर्थे सारसायनभक्तम् इति उदाहरणम् अस्माभिः दृष्टम्। ततश्च अग्रिमं सूत्रं पठितम् अस्माभिः सोऽस्यादृति छन्दसः प्रगाथेषु इति। नाम सः अस्य प्रगाथस्य आदिः अस्ति इत्यस्मिन् अर्थे तत्र छन्दोवाचकात् शब्दात् स्वार्थे छन्दोवाचकात् शब्दात् तत्र यथाविहितं प्रत्ययः भवति इति पठितं। यथाविहितं च प्रत्ययः अण एव। अतः तत्र अणः एव प्रवृत्त्या अस्माभिः पङ्क्तिः आदिः अस्य प्रगाथस्य इत्यस्मिन् अर्थे पाङ्क्तः इति उदाहरणं साधितम्। अतः पाङ्क्तः प्रगाथः इति उदाहरणस्य तत्र अस्माभिः सिद्धिः कृता। ततश्च तत्र वार्तिकान्तरम् अग्रे नाम वार्तिकम् अग्रे आरब्धव्यं वर्तते। गतपाठे तु अस्माभिः एतावानेव विषयः च पठितः। अष्टादशः गतपाठः एवम् आसीत्। अधुना तावत् रक्ताद्यर्थकप्रकरणस्य तत्र अस्माकं क्रमे 19 पाठः आरब्धः भवति। अस्मिन् 19 पाठे
अस्माभिः अग्रे वार्तिकं पठनीयमस्ति, परन्तु ततः पूर्वं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः का आसीत् तद् द्रष्टव्यं। तत्र अन्तिमा पङ्क्तिः एवं पठिता आसीत् गतपाठस्य अन्ते, पङ्क्तिश्छन्दस्का ऋक् आदिः यस्य प्रगाथस्य सः पाङ्क्तः प्रगाथः इत्युच्यते इत्यर्थः इति तत्र पठितम्। इदानीं तत्र अस्माभिः वार्तिकम् एकं पठनीयं वर्तते। तत्र वार्तिकम् एवं वर्तते, स्वार्थ उपसङ्ख्यानम् इति अस्ति वार्तिकम्। स्वार्थे उपसङ्ख्यानम् इति पदच्छेदः। स्वार्थे स्वस्य अर्थः स्वार्थः, तस्मिन् स्वार्थे इति तत्र सप्तमीविभक्तेः एकवचनम् अवगन्तव्यम्। उपसङ्ख्यानम् इति प्रथमाविभक्तेः एकवचनं वर्तते। कथयति, नाम अर्थः कः इति चेत् तद् कथयति। छन्दोवाचिभ्यः, नाम छन्दोवाचकाः सन्ति ये शब्दाः, छन्दस् इति शब्दस्य अनुवर्तनं सूत्रात् भवति। सोऽस्यादितिच्छन्दसः प्रगाथेषु इत्यस्मात्, अतः तत्र उच्यते छन्दोवाचिभ्यः, नाम छन्दोवाचकाः सन्ति ये शब्दाः तेभ्यः स्वार्थे अणादिप्रत्ययस्य उपसङ्ख्यानं कर्तव्यं। नाम विशेषेण विहितश्चेत् तर्हि सः अपवादः प्रत्ययः, विशेषेण न विहितश्चेत् तर्हि औत्सर्गिकः अण एव। अतः अणादिप्रत्ययस्य उपसङ्ख्यानम् इत्युक्तम्। स्वार्थे अपि छन्दोवाचकेभ्यः प्रत्ययः भवति इति। यद्यपि तत्र तद्धितेषु स्वार्थिकप्रकरणं सर्वान्ते पठिष्यते इति वयं जानीमः। तथापि प्रकृते इदं प्रसङ्गानुरोधेन, नाम छन्दसाम् अत्र विषयः उच्यमानः वर्तते इति कृत्वा प्रसङ्गानुरोधेन अणादयः एते छन्दोवाचकेभ्यः शब्देभ्यः स्वार्थे अपि भवन्ति इति कृत्वा अत्र उक्तं। यद्यपि विस्तरेण अग्रे पठनीयम् अस्ति इति तु वयं जानीमः एव सम्यक्। एवञ्च तत्र इति वार्तिकस्य अर्थः ज्ञातः। उदाहरणं साधनीयम्। उदाहरणं प्रदत्तं किं मूले पश्यन्तु। त्रिष्टुबेव त्रैष्टुभम् इति। तत्र व्याख्याता कथयति क्लीबत्वं लोकात् इति। नाम त्रैष्टुभम् इति नपुंसकलिङ्गत्वं तु लोकात् गृह्यते, लोके तथा व्यवह्रियते, अतः अस्माभिः अपि नपुंसकत्वमेव व्यवह्रियते इत्यर्थः। समीचीनम्। आम्, तर्हि तत्र कः विषयः इति चेत् त्रैष्टुभम् इत्यस्य अर्थः कः इति चेत् मूले उक्तं त्रिष्टुबेव एवं खलु। त्रिष्टुभ् इति मूलशब्दः भवति भकारान्तः। तत्र सः छन्दो विशेषः अथवा तत् छन्दः भवति, छन्दसः नाम भवति। तर्हि त्रिष्टुप् इत्यस्मिन् एव अर्थे, नाम त्रिष्टुप् इति छन्दः, तर्हि तस्मिन् एव अर्थे, नाम तत् त्रिष्टुप् एव त्रैष्टुभं भवति। स्वस्य अर्थः स्वार्थः। त्रिष्टुप् इत्यस्य कः अर्थः? नाम तत्र अक्षरस्य अथवा अक्षराणां इयत्ताविधायकः कश्चन नियमविशेषः, यस्य नियमविशेषस्य नाम त्रिष्टुभ् अथवा त्रिष्टुप् इति वर्तते। एवं खलु। तर्हि तत् त्रिष्टुप् एव त्रैष्टुभमपि भवति, अर्थव्यत्यासो नास्ति। अतः त्रिष्टुप् शब्दात् स्वार्थ उपसङ्ख्यानमित्यनेन वार्तिकेन विशेषविधानाभावात् औत्सर्गिकः अण एव भवति। अतः त्रिष्टुभ् इति मूलशब्दः उक्तः एव मया, त्रिष्टुप् इति। त्रिष्टुभ् इति भकारान्तः सः शब्दः प्रथमाविभक्तेः एकवचने त्रिष्टुप् इति रूपद्वयं भवति। अस्तु, जष्ट्वेन वैकल्पिकचर्त्वेन च, परन्तु अत्र तु प्रक्रियायां त्रिष्टुप् एव इति विग्रहे स्वीकृते त्रिष्टुभ् इत्यस्मात् शब्दात् तत्र स्वार्थिकः अणप्रत्ययः त्रिष्टुभ् आदिवृद्धिः, त्रैष्टुभ् त्रैष्टुभ
सु अं पूर्वरूपं त्रैष्टुभम् इति रूपं सिद्ध्यति। कोऽर्थः? त्रिष्टुप् इत्येव अर्थः इत्यर्थः। सम्यक् इति तत्र अयं विशेषः एतद्वार्तिकस्थः भवति। तदधुना वयं तत्र अग्रिमं तत्र सूत्रं पठामः। तदर्थं तदेव अष्टाध्यायी पुनः अनुसर्तव्या, ततः एव अग्रे गन्तव्यं। तत्र सूत्रकारः अपि अष्टाध्यायी क्रमम् आश्रित्य एव सोऽस्यादिरितिच्छन्दसः प्रगाथेषु इति सूत्रानन्तरं विद्यमानं सूत्रं पठन् अस्ति। सूत्रम् एवं भवति: सङ्ग्रामे प्रयोजनयोद्धृभ्यः इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। सङ्ग्रामे इति सप्तमी विभक्तेः एकवचनं भवति। प्रयोजनयोद्धृभ्यः इत्यत्र पञ्चमी विभक्तेः बहुवचनं भवति। तत्र प्रयोजनयोद्धृभ्यः इत्यत्र समासः अस्ति, तस्य विग्रहः द्रष्टव्यः। प्रयोजनानि च योद्धारश्च प्रयोजनयोद्धारः तेभ्यः प्रयोजनयोद्धृभ्यः एवं रीत्या तत्र विग्रहः कर्तव्यः भवति। समीचीनं। तत्र अग्रे किं किम् अनुवर्तते तद् द्रष्टव्यं। सोऽस्यादृति इत्यादिना इत्यस्मात् सूत्रात् सोऽस्य इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि लभ्यते। किं कथयति व्याख्याता, तत् पश्यामः। कथयति अनुवर्तते इति मूले पश्यन्तु। सोऽस्य इत्यनुवर्तते, तत्तु अस्माभिः दृष्टमेव, मूलेपि ग्रन्थकारः कथयन् अस्ति। तथा च नाम सोऽस्य इति अनुवर्तते, अतः अर्थः कः सूत्रस्य तदुच्यते। तथा च सङ्ग्रामे इति सप्तम्यन्तं षष्ठ्या विपरिणतं नाम सङ्ग्रामे इति तत् सप्तमी अस्ति खलु, तस्य षष्ठ्यन्ततया विपरिणामो भवति। विपरिणतं तत्र अस्य इत्यनेन अन्वेति। सङ्ग्रामे इति यत् सप्तम्यां वर्तते तस्य षष्ठ्यन्ततया विपरिणामो भवति, तस्य अन्वयः अस्य इत्यनेन भवति। तदस्य सङ्ग्रामस्य प्रयोजनम् एवं रीत्या आहत्य सूत्रार्थः फलति इति। तदस्य सङ्ग्रामस्य प्रयोजनं। सम्यक्। अथवा अग्रे गते ते अस्य सङ्ग्रामस्य द्वितीयः अर्थः अस्ति। एकः अर्थः तदस्य सङ्ग्रामस्य प्रयोजनं। यतः सूत्रे विषयद्वयमुक्तमस्ति, प्रयोजनमित्येकं, योद्धारः इति च अपरं। तर्हि तदस्य सङ्ग्रामस्य प्रयोजनम् इति एकः अर्थः। ते अस्य सङ्ग्रामस्य योद्धारः इति च अपरः अर्थः। इत्यस्मिन् अर्थे कथयति इत्यर्थे प्रयोजनयोद्धृवाचिभ्यः नाम प्रयोजनवाचकाः सन्ति ये शब्दाः तेभ्यः, योद्धृवाचकाः सन्ति ये शब्दाः तेभ्यः, अथवा योद्धृवाचिनः सन्ति ये शब्दाः तेभ्यः। कथयति प्रथमान्तेभ्यः अणादयः स्युः इत्यर्थः। नाम प्रथमान्ताः ये सन्ति शब्दाः तेभ्यः अणादिप्रत्ययाः भवन्ति इति अर्थः प्रकृते सूत्रस्य भवति इत्यर्थः। तर्हि तत्र उदाहरणं तदस्यां पश्यन्तु। तदस्यां नैव, तदस्याम् इत्यतः तु अग्रिमं सूत्रम् आरब्धवान् व्याख्याता। उदाहरणानि अस्माभिः द्रष्टव्यानि। तर्हि तत्र उच्यते प्रथमस्य उदाहरणस्य विग्रहम् अपि उदाहरणमपि मूले एव ग्रन्थकारः कथयन् अस्ति। पश्यन्तु किं कथयति। सुभद्रा प्रयोजनम् अस्य सङ्ग्रामस्य इति। सौभद्रः सङ्ग्रामः, सुभद्रा काचित् सा अस्य सङ्ग्रामस्य प्रयोजनम् अस्ति। सङ्ग्रामो नाम युद्धम्, अथवा अर्थान्तरमपि सङ्ग्रामशब्दस्य भवितुम् अर्हति। तर्हि
परन्तु प्रकृते प्रसङ्गानुरोधेन युद्धम् इत्येव अर्थः ग्राह्यः इति भाति। तर्हि किमुक्तं? सुभद्रासङ्ग्रामः, सुभद्राप्रयोजनम् अस्य सङ्ग्रामस्य, नाम अयं सङ्ग्रामः कृतः कुतः कृतः, किमर्थं तत्र अस्य सङ्ग्रामस्य कारणं किम् इति चेत् सुभद्रा। सुभद्रा किमर्थं कारणं? तत्र तु ऐतिह्यं द्रष्टव्यम्, इतिहासः द्रष्टव्यः। काचित् सुभद्रा अस्ति, तस्याः रक्षणं वा, तस्याः प्राप्तिः वा, किमपि वा, एतादृशानि प्रयोजनानि अथवा एतादृशप्रयोजनावच्छिन्न अथवा प्रयोजनयुक्ता या सा सुभद्रा वर्तते। अतः अस्य सङ्ग्रामस्य प्रयोजनं सुभद्रा वर्तते। अतः अयं सङ्ग्रामः सौभद्रः सङ्ग्रामः भवति। अतः प्रयोजनवाचकः शब्दः अत्र सुभद्रा वर्तते। तस्मात् प्रथमान्तात् प्रकृते अण इति प्रत्ययः भवति। औत्सर्गिकः अणैव भवति विशेषविधानाभावात्। सम्यक्। अतः सुभद्रा अण आदिवृद्धिः, सौभद्रा तत्र आकारलोपः, सौभद्र सौभद्रा सुप्रत्ययः सस्य ऋत्वे विसर्गे सति सौभद्रः इति तत्र रूपं सिद्धं भवति। समीचीनं। ततः परं भरताः इदानीं नाम तत्प्रयोजनमस्य सङ्ग्रामस्य इत्यस्मिन् अर्थे उदाहरणं दृष्टम् अस्माभिः। इदानीं ते योद्धारः अस्य सङ्ग्रामस्य, प्रयोजनार्थः सम्पन्नः। इदानीं योद्धर्थः स्वीकर्तव्यः। ते योद्धारः अस्य सङ्ग्रामस्य इत्यस्मिन् अर्थे उदाहरणं पश्यन्तु। भरताः योद्धारः अस्य सङ्ग्रामस्य भारतः इति। एवं खलु? भरतवंशीयाः वयं सर्वेपि ये भारते भवामः, ते योद्धारः अस्य सङ्ग्रामस्य। सः अयं सङ्ग्रामः कः? भारतः इति। तर्हि अत्र भवतां महाभारतः इति सङ्ग्रामः यः प्रवृत्तः तस्यापि व्युत्पत्तेः विशेषः अत्र स्पष्टः भविष्यति। महाश्चासौ भारतश्च महाभारतः। तर्हि पश्यन्तु, वयं अत्र भरताः ये स्मः वयं, नाम भरतराज्ये भरतदेशे ये वसामः ते वयं भरताः। ते योद्धारः, नाम इदानीं कौरवाः अपि भरताः एव खलु। अपि च एते पाण्डवाः अपि भरताः एव। अतः कुतः? भारतवर्षे एव ते आसन् इति कृत्वा। अतः मिथः भरताः एव योद्धारः तस्य सङ्ग्रामस्य आसन् इति कृत्वा, अथवा तेन अन्येपि भवितुमर्हन्ति। तत्र मिथः वा अथवा कञ्चन प्रतिभा तथापि शक्यते। वयं यथा अद्यत्वे पाकिस्तानदेशं तत्र विरुद्ध्य आक्रमणं कर्तुं तेषु युद्धं कुर्मः। तर्हि तत्र युद्धं कर्तुं के वा गच्छन्ति? भरताः एव खलु गच्छन्ति। भरतपुत्राः अर्थात् भारतदेशीयाः एव खलु गच्छन्ति। अतः ते प्रयोजनं यदा तस्य अमुकस्य सङ्ग्रामस्य प्रयोजनं न, ते योद्धारः यदा तस्य अमुकस्य सङ्ग्रामस्य भवन्ति, तर्हि सः सङ्ग्रामः भारतः सङ्ग्रामः इत्युच्यते। अपि च भरतस्य अपत्यं पुमान् भारतः, सः विषयः भिन्नः। तत्र अपत्यार्थः वर्तते, परन्तु प्रकृते तु तत्र सङ्ग्रामे प्रयोजनयोद्धृभ्यः इति विषयः इति प्रसङ्गः तत्र वर्तते। तर्हि यस्य सङ्ग्रामस्य योद्धारः ये सन्ति ते भरताः सन्ति। ते भरताः यस्य सङ्ग्रामस्य सः सङ्ग्रामः भारतः इति इदम् उदाहरणं सिद्ध्यति। भरतशब्दात् अणि सति आदिवृद्धौ अकारलोपे सति भारत सुप्रत्ययः सस्य ऋत्वे विसर्गे सति भारतः इति रूपं सिद्ध्यति। यद्यपि महाभारतम् इति तु नात्र व्याख्यातं, भारतः इत्येव व्याख्यातं। महाभारतम् इति नपुंसकलिङ्गे यदि, तर्हि तत्र कथं सङ्गतिः, कथं व्युत्पादनं कर्तव्यं तदपि चिन्तनीयम्। तत्र कदाचित् सङ्ग्रामस्थाने युद्धम् इति अध्याहर्तव्यं स्यात्, अथवा अन्या काचित् युक्तिः तत्र रूपसिद्धेः स्यात्। कदाचित् अग्रे आगच्छेत्, नागमिष्यति, तर्हि एवं प्रकारेण तत्र
साधुत्वं यदि अस्ति तर्हि व्युत्पादनाय कश्चन प्रयासः कर्तुं शक्यते। भवतु। भारतः इति प्रयोगस्तु निर्विवादः एव अस्ति प्रकृते। विशिष्टे यस्मिन् अर्थे अस्माभिः अयम् अर्थः प्रयुक्तः वर्तते तस्मिन्। समीचीनं भवतु इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। तदधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं तत्र भवति एवं रीत्या तदस्यां प्रहरणमिति क्रीडायां इति। तत्र तदस्याम् इति नाम पदच्छेदः द्रष्टव्यः। तत् इति प्रथमाविभक्तेः एकवचनम्, अस्याम् इति सप्तमीविभक्तेः एकवचनं, तत् इति इत्यत्र कः मूलशब्दः? तद् इति दकारान्तः सर्वनामशब्दः नपुंसकलिङ्गे तद् भवति तद् इति। अस्याम्, अस्याम् इत्यत्र इदम् इति शब्दः भवति मूलतः, तस्य स्त्रीलिङ्गे सप्तमीविभक्तेः एकवचने अस्याम् इति रूपं भवति। ततः प्रहरणं, प्रहरणमिति प्रथमाविभक्तेः एकवचनं भवति। ततः इति इति अव्ययपदं भवति। ततः क्रीडायां, क्रीडायाम् इति क्रीडा इति शब्दस्य सप्तमीविभक्तेः एकवचनं भवति। अणः, अणः इति प्रथमाविभक्तेः एकवचनं भवति। अतः तत्र अनुवर्तनं किं किं भवति तद् द्रष्टव्यं। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात् वा इत्यादिकं सर्वमपि अत्र अनुवृत्तं भवति। शोभनम्। अस्तु, तर्हि सूत्रार्थः द्रष्टव्यः, व्याख्याता किं कथयति तद् द्रष्टव्यः। व्याख्याता साक्षात् सूत्रार्थमेव कथयन् अस्ति। पश्यन्तु, तद् अस्यां क्रीडायां प्रहरणम्, एवं खलु? तत्र प्रहरणम् अर्थात् आयुधम् अथवा प्रहारः, शस्त्रविशेषो वा, एवं खलु? तद् अस्यां क्रीडायां प्रहरणम् इत्यस्मिन् अर्थे अग्रे कथयति प्रथमान्तात् प्रहरणवाचकात्। यतः प्रहरणं तत्र प्रथमान्तमेव अस्ति खलु। प्रहरणं प्रहरणवाचकात् णप्रत्ययः स्यात्। यद्यपि प्रथमं पदं तद्, परन्तु तत् कस्य विशेषणं? तत् प्रहरणम् इत्यस्य विशेषणम्। अतः प्रथमान्तात् प्रहरणवाचकात् शब्दात् णप्रत्ययो भवति। कस्मिन् अर्थे? तत् अस्यां प्रहरणम्। अस्यामपि कस्याम्? अस्यां क्रीडायाम् इति। नाम युद्धादिकं नास्ति अत्र, अत्र क्रीडा अस्ति। तादृशी क्रीडा यस्यां क्रीडायां केनचन आयुधेन वा अथवा कस्माच्चित् प्रकारेण वा तत्र प्रहरणं क्रियते इत्यर्थः। सम्यक्। तदेव इदानीं प्रहरणम् इत्यस्य अर्थमपि अग्रे कथयन् अस्ति तत्र व्याख्याता। किं कथयति पश्यन्तु। प्रह्रियते अनेन इति प्रहरणम् आयुधं, नाम येन प्रहारः क्रियते तत् प्रहरणं भवति। तत् किम्? आयुधं भवति। समीचीनम्। एवञ्च सूत्रार्थः ज्ञातः, प्रहरणं किं भवति इत्यपि ज्ञातं। ततः इदानीम् उदाहरणानि साधनीयानि वर्तन्ते। तत्र उदाहरणमुच्यते। प्रथमम् उदाहरणं मूले पश्यन्तु। दण्डः प्रहरणम् अस्यां क्रीडायां दाण्डा। तर्हि सा क्रीडा का भवति? दाण्डा क्रीडा भवति, यस्यां क्रीडायां दण्डेन प्रहरणं क्रियते। अतः तत्र प्रहरणवाचकः शब्दः कः? दण्ड इति शब्दः वर्तते। अतः तेन दण्ड इति शब्देन तत्र अण इति प्रत्ययः वक्तव्यः। तत्र दण्ड इति प्रातिपदिकं स्वीकर्तव्यं। दण्ड इत्यस्मात् प्रातिपदिकात् तदस्यां प्रहरणं, दण्डः अस्यां क्रीडायां प्रहरणमिति विग्रहः कर्तव्यः।
ततः दण्ड इत्यस्मात् शब्दात् अण् प्रत्ययः आदिवृद्धिः दाण्ड अण् भत्वात् अलोपः दाण्ड् अ पुनः दाण्ड इत्यवस्थायां कथयति क्षन्तव्यः अण् प्रत्ययः नास्ति खलु अण प्रत्ययः अस्ति दण्ड अण अण इत्यस्यापि अ एव अवशिष्यते सोऽपि णिदेव एवं किल अणप्रत्ययः अपि णित् अस्ति अतः णित्वात् तद्धितेषु च आदेः इत्यनेन आदिवृद्धिः भवति अतः दाण्ड अ इत्यवस्थायां दाण्ड इत्यत्र डकारात् परतः विद्यमानः यः अकारः तस्य भत्वात् लोपः भवति दाण्ड अ तदनन्तरम् अजाद्यतष्टाप् इत्यनेन टापि सति दाण्डा इति रूपं भवति व्याख्याता कथयति अणितु ङीप् स्यात् इति भावः यदि अणप्रत्ययः अत्र कृतः स्यात् तर्हि तु ङीप् प्रत्ययः स्यात् तथा च दाण्डी इति प्रयोगः स्यात् परन्तु प्रयोगः कः अपेक्षितः प्रयोगः दाण्डा इत्येव अपेक्षितः अतः टापः एव प्रसक्तिः अत्र भवतु तदर्थम् अणप्रत्ययस्य विधानं कृतं न तु अणः अतः अणप्रत्ययोऽयम् अणः उत्सर्गस्य अपवादः अथवा उत्सर्गस्य अणः अपवादः सम्यक् अग्रिमा तत्र रूपसिद्धिः कर्तव्या वर्तते मौष्टा तत्र कथं विग्रहः व्याख्यातारं पश्यन्तु मुष्टिः प्रहरणम् अस्यां क्रीडायां नाम यस्यां क्रीडायाम् अस्माभिः मुष्ट्या प्रहारः क्रियते सा क्रीडा मौष्टा क्रीडा भवति अतः तत्र प्रकृते मुष्टिः प्रहरणम् अस्यां क्रीडायाम् इत्यस्मिन् अर्थे मुष्टि इत्यस्मात् शब्दात् तदस्यां प्रहरणमिति क्रीडायाण्णः इत्यनेन सूत्रेण अणप्रत्ययः का स्थितिः मुष्टि अण आदिवृद्धिः माष्टि क्षन्तव्यः आदौ उकारः अस्ति खलु तस्य औ इति वृद्धिः मौष्टि अ इत्यवस्थायां भत्वात् इकारस्य लोपः मौष्ट अ अणप्रत्ययस्य अ खलु अवशिष्टः अतः अदन्तत्वात् टापि सति मौष्टा इति रूपं सिद्धं भवति सम्यक् तत्र तदेव व्याख्यात्रा उक्तमेव मुष्टिः प्रहरणम् अस्यां क्रीडायाम् इति विग्रहः एवं खलु अग्रे कथयति अणितु ङीप् स्यात् इति भावः नैव तत्तु पूर्वमुक्तम् अस्तु इदम् उदाहरणं प्रकृते दत्तम् अयमेव च विशेषः प्रकृते भवति वृत्तौ अपि इमानि एव उदाहरणानि एतदुदाहरणद्वयमेव तत्रापि वर्तते अस्तु इदानीम् अग्रिमं सूत्रं वयं पठामः अग्रिमं सूत्रं भवति एवं घञः सास्यां क्रियेति ञः इति एवं खलु तत्र घञः इति पञ्चम्यन्तं पदं भवति पञ्चमीविभक्तेः एकवचनान्तं सा इति प्रथमाविभक्तेः एकवचनं भवति अस्याम् इति सप्तमीविभक्तेः एकवचनं भवति क्रिया इति प्रथमान्तम् इति अव्ययं ञः इति प्रथमान्तं सम्यक् प्रकृते किं किम् अनुवर्तते तद्द्रष्टव्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अत्र लभ्यन्ते समीपवर्तिभिः सूत्रैः समीपवर्तिभ्यः सूत्रेभ्यः अत्र किमपि नानुवर्तते अस्तु इदानीं किं कथयति व्याख्याता तद्द्रष्टव्यम् अस्याम् इत्यनन्तरं एवं खलु तत्र घञः सास्याम् इति खलु उच्यते तत्र कथयन्नस्ति नाम अस्यां नाम कस्यां तर्हि तत्र कथयति अस्याम् इत्यनन्तरं नाम सूत्रे अस्यां नाम सा इति प्रथमं पदं खलु द्वितीयं पदम् अस्यां तदनन्तरम् इति कथयति मृगयायाम् इति मृगया नाम आखेटः हिन्दीभाषायां शिकार इति कथयन्ति शुद्धहिन्दीभाषायां तु मृगया इत्येव अस्तु मृगयायाम्
इत्यादि स्त्रीलिङ्गविशेष्यम् अध्याहार्यं अस्याम् नाम कस्यां मृगयायाम् इति विशेष्यपदं तत्र किमपि अध्याहृत्य तत्र आनेयम् इति अग्रे कथयति। सा क्रिया अस्यां मृगयादिक्रियायाम् इत्यर्थे घयन्तप्रकृतिकप्रथमान्तात् क्रियावाचिनः ञः स्यात् इत्यर्थः। एवं खलु पश्यन्तु, नाम सा क्रिया अस्यां मृगयादिक्रियायां, सा मृगया क्रिया एव भवतु इति न, अन्यापि क्रिया भवितुम् अर्हति इति। अतः उच्यते क्रियायाम् इत्यर्थे घयन्तप्रकृतिकप्रथमान्तात्, नाम प्रथमान्तं पदं कीदृशं स्यात्, यस्य प्रकृतिः घयन्ता स्यात्, घञप्रत्ययान्ता स्यात्। उदाहरणे स्पष्टीभविष्यति तत्। एवं खलु, घयन्तप्रकृतिकप्रथमान्तात्। अग्रे उच्यते क्रियावाचिनः, नाम क्रियावाचकः सः शब्दः स्यात् घयन्तः। कः प्रत्ययः भवति? ञः। ञः इति स्यात् इति, ञः इति प्रत्ययो भवति इत्यर्थः इति सरलतया सूत्रार्थः उक्तः। कथयति फलितमाह, नाम सूत्रार्थं कथयति। किं कथयति उपरि पश्यन्तु। घयन्तादित्यादिना घयन्तात् क्रियावाचिनः प्रथमान्तात् अस्याम् इति सप्तम्यर्थे, अस्यां कस्यामपि मृगयायां वा अथवा कस्याञ्चिदपि वा क्रियायां अस्याम् इति सप्तम्यर्थे स्त्रीलिङ्गे ञप्रत्ययः स्यात्। अस्याम् इति स्त्रीलिङ्गनिर्देशात् तत्र स्त्रीलिङ्गे ञप्रत्ययः स्यात् इति तत्र उक्तम्। शोभनं। तर्हि अग्रे अत्र कश्चन विषयः उच्यते। किम्? घयः इति मूले उक्तं खलु, व्याख्याता कथयन्नस्ति कृद्ग्रहणादिति, नाम मूले उक्तं किमुक्तं पश्यन्तु। घयः इति कृद्ग्रहणात् गतिकारकपूर्वस्यापि ग्रहणम्। एवं खलु, कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषा अस्माभिः समासेषु पठिता खलु, वा न वा? एवं किल, कृतग्रहणे कर्तृकरणे कृताबहुलम् इत्यत्र पठिता, इत्यत्र एषा परिभाषा वा वार्तिकं वा पठितमासीत्। कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति मूले उक्तं। तर्हि घयः इति कृतग्रहणात्, नाम घञ् प्रत्ययः एषः कृत्प्रत्ययः, न तु तद्धितप्रत्ययः। अतः धातोः कृतप्रत्ययाः एव विधीयन्ते। अतः घञ् प्रत्ययः एषः कृतप्रत्ययः इति कृत्वा घञः इति कृतग्रहणात् गतिकारकपूर्वस्यापि ग्रहणं, नाम गतिसंज्ञकस्य गतिपूर्वकः यः शब्दः तस्य, कारकपूर्वकश्च यः शब्दः तस्यापि ग्रहणं भवति इत्यर्थः। सम्यक्। एवञ्च तत्र अग्रे कथिति व्याख्यातः तत्प्रयोजनम् अनुपदमेव वक्ष्यते। नाम किमर्थमत्र सः न्यायः स्मारितः ग्रन्थकारेण, नाम घञ् इति कृत् वर्तते, अतः कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणं भवति। अस्य प्रयोजनं किं? तत्तु अनुपदमेव वक्ष्यते। अर्थात् अनुपदमेव वयम् अधुना एकस्य उदाहरणस्य तत्र सिद्धिं करिष्यामः। तस्मिन् उदाहरणे तद् वक्ष्यते इत्यर्थः। सम्यक्। आम्, तर्हि ततः इदानीम् उदाहरणम् अस्माभिः अग्रे द्रष्टव्यं वर्तते। किम् उदाहरणं निर्मास्यते? उदाहरणं निर्मातव्यं वर्तते। श्येनपातः अस्यां वर्तते इति श्यैनं पाता मृगया इति। परन्तु उदाहरणं किं? श्यैनं पाता इति उदाहरणं साधनीयं वर्तते। परन्तु तस्मिन् उदाहरणे मुमागमस्य अपेक्षा अस्ति। अतः मुमागमविधायकं षष्ठाध्यायस्थं सूत्रम् अत्र वदन् अस्ति मध्ये। सम्यक्। अस्तु, तर्हि घञस्सास्यां क्रियेति ञः इति सूत्रे यावान् विशेषः एतावत्पर्यन्तं, नाम तस्य सूत्रार्थः यः दृष्टः अस्माभिः सः बुद्धौ स्थापनीयः। तं सूत्रार्थं बुद्धौ स्थापयन्तः वयम् इदानीं मुमागमव्यवस्थां, नाम साधयिष्यमाणः यः प्रयोगः तस्मिन् मुमागमः भवति मध्ये, तां मुमागमव्यवस्थां वयम् अधुना द्रक्ष्यामः। सम्यक्।
सूत्रं भवति, मुमागमविधायकं सूत्रं भवति। श्येनतिलस्य पाते ञे इति। तत्र वयं पश्यन्तः स्मः यत् षष्ठाध्यायस्य तत्र तृतीयपादस्य तदा एकसप्ततितमं सूत्रं भवति। सम्यक्। तत्र षष्ठाध्यायस्य तृतीयपादस्य सत्यं श्येनतिलस्य तस्य पदच्छेदं पश्यामः। श्येनतिलस्य श्येनतिलस्य तत्र षष्ठीविभक्तिः अस्ति, एकवचनं च वर्तते। अग्रिमं पदं पाते, पाते इति सप्तमीविभक्तिः, एकवचनं च वर्तते। ततः ञे, ञे इति सप्तमीविभक्तेः एकवचनं भवति। सम्यक्। अतः प्रकृते विग्रहः द्रष्टव्यः। आदौ श्येनतिलस्य इति समस्तपदं वर्तते, तस्य विग्रहः। श्येनश्च तिलश्च श्येनतिलं तस्य श्येनतिलस्य प्रकृते समाहारद्वन्द्वः आश्रितः वर्तते। अन्यथा श्येनतिलयोः इति भवति स्म, परन्तु समाहारद्वन्द्वे नपुंसकमेव एकवचनमेव च इति अस्माभिः समासेषु पठितं वर्तते। अतः श्येनतिलस्य इति भवति। सम्यक्। प्रकृते व्याख्याता कथयति पश्यन्तु। मुमागम इति नाम सूत्रार्थम् उक्तवान् कः ग्रन्थकारः पश्यन्तु किं कथयति। सूत्रार्थं पश्यन्तु। श्येनतिल इत्येतयोः, श्येनतिल एतयोः अर्थात् इति एतत् शब्दद्वयं यद् वर्तते तयोः मुमागमः स्यात्। नाम मुम् इत्यस्य आगमः भवति कदा? ञप्रत्यये परे, नाम ञप्रत्ययः यदा परतः भवति तदा। सम्यक्। पातशब्दे उत्तरपदे, नाम श्येनशब्दस्य मुं च मित् वयं जानीमः, अतः मिदचोन्त्यात् परः इति परिभाषा स्वयमेव तत्र आगत्य उपस्थिता भवति। अतः श्येन इत्यस्य मुमागमो भवति, तिल इत्यस्यापि मुमागमो भवति, परन्तु कदा? यदा परतः ञ इति प्रत्ययः भवति तदा। सम्यक्। एवञ्च ञप्रत्यये परे क्षन्तव्यः स्यात्। ञप्रत्यये परे पादशब्दे उत्तरपदे, नाम पाद इति न पात, पातशब्दः यदा परतः भवति सोऽपि कीदृशः? ञप्रत्ययान्तः अपेक्षितः। पातशब्दः अपि नाम पातशब्दात् परतः ञप्रत्ययोऽपि अपेक्षितः। अर्थात् आदौ श्येनशब्दः अथवा पातशब्दः, तदनन्तरं क्षन्तव्यः आदौ श्येनशब्दः अथवा तिलशब्दः, तदनन्तरं पातशब्दः, श्येनपात अथवा तिलपात, तदनन्तरमपि ञ इति प्रत्ययः अपेक्षितः। अन्यथा न। केवलः पातशब्दः एव परतः न, परन्तु कीदृशः? ञप्रत्ययान्तः पातशब्दः परतः अपेक्षितः। उत्तरपदे इत्युक्तं, तत्र उत्तरपदे अलुगुत्तरपदे इत्यस्मात् उत्तरपदे इत्यस्य अनुवर्तनं भवति। तत् कथयिष्यति, व्याख्यातारम् अनुसरन्तु। कथम् अयम् अर्थः लब्धः तत्सर्वं कथयन् अस्ति व्याख्याता। पश्यन्तु। मुमागम इति नाम अरुर्द्विषदजन्तस्य मुम् इत्यतः तदनुवृत्तेरिति भावः, नाम तस्मात् अयं मुम् अनुवर्तते इत्यर्थः। ततः ञप्रत्यये इति नाम ञप्रत्यये परे यः पातशब्दः इति एवं खलु, तस्मिन् इत्यर्थः। नाम तादृशः पातशब्दः परतः अपेक्षितः यस्मात् परः ञ इति प्रत्ययः भवति इति। अग्रे कथयति उत्तरपदे इति। तत्र उत्तरपदे तत्र उच्यते अलुगुत्तरपदे इति तदधिकारादिति भावः, नाम अलुगुत्तरपदे इत्यस्मात् उत्तरपदे इति अनुवर्तते इत्यर्थः। सम्यक्। ततः परं तत्र सूत्रार्थः दृष्टः। इदानीम् उदाहरणं साधनीयं। किं? श्येनपातः अस्यां वर्तते। अस्यां कस्याम्? अस्यां मृगयायां। सा तु काचित् तत्र क्रिया अध्याहर्तव्या।
नाम विशेष्यपदं तत्र स्त्रीलिङ्गे विद्यमानं किमपि अध्याहर्तव्यम्। अतः आदौ एव व्याख्यात्रा उक्तमासीत् किं नाम अस्याम् एतदनन्तरं मृगयायाम् इति इत्यादि क्रिया तत्र अध्याहार्या इति। मृगयायाम् इत्यादि स्त्रीलिङ्गविशेष्यम् अध्याहार्यम् इति तेन पूर्वमेव उक्तम्। अतः तत्र पातः इति शब्दस्य अर्थम् आदौ कथयति नाम श्यैनं पाता इति खलु उदाहरणं साधनीयं। तर्हि विग्रहः कथं? विग्रहमूले उक्तः एव श्येनपातः अस्यां वर्तते इति विग्रहः। तर्हि तत्र श्येनपातशब्दात् ञप्रत्ययः अत्र करिष्यते, एवं खलु? तदर्थं सूत्रमस्ति घञः सास्यां क्रियेति ञः, नाम घयन्तात् क्रियावाचिनः प्रथमान्तात् अस्याम् इत्यस्मिन् अर्थे इति सप्तम्यर्थे स्त्रीलिङ्गे ञप्रत्ययः भवति इति। सम्यक्। तर्हि तत्र कथयति आदौ पातः नाम इत्यस्य अर्थं कथयति व्याख्याता। पतनं पातः, भावे घञ् नाम भावे अत्र घञ् प्रत्ययो भवति इत्यर्थः। अग्रे उच्यते श्यैनं पातेति, तत्र कथयति श्येनपातशब्दात् घयन्तात् ञप्रत्ययः। श्येनपातशब्दः भवति स च घयन्तः वर्तते। कुतः? पत् धातोः घञ् प्रत्यये सति पातशब्दः सिद्ध्यति। अतः अयं पात इति शब्दः घयन्तः वर्तते इत्यर्थः। सम्यक्। अतः प्रकृते का स्थितिः नाम का स्थितिः जाता? श्येनपात ञ तदेव कथयति अग्रे घयन्तात् ञः नाम घञ् प्रत्ययान्तता अस्य वर्तते। अतः तदन्तात् ञप्रत्ययो भवति। तच्च तदर्थञ्च सूत्रं वर्तते घञः सास्यां क्रियेति ञः इति। अतः किमुक्तं? घयन्तात् ञः नाम घञ् प्रत्ययान्तात् प्रकृते ञप्रत्ययो भवति इत्यर्थः। सम्यक्। का स्थितिः जायते? श्येनपात ञ इति। श्येनपात ञ इत्यवस्थायां ञ इत्यत्र यः ञकारः अस्ति तस्य चुरु इत्यनेन इतसंज्ञा भवति। कः अवशिष्यते? अ इत्येव अवशिष्यते। अतः श्येनपात अ इति जायते। श्येनपात अ इत्यवस्थायां तत्र ञ इति ञित् अस्ति, अतः आदिवृद्धिः भवति। शयनपात आ भत्वात् तकारोत्तरवर्तीयः अकारः तस्य लोपः भवति। शयनपात इति भवति। समीचीनम्। ततश्च प्रकृते मुमागमः अपि खलु कर्तव्यः। इदानीं ञप्रत्ययः यदा कृतः तदा मुमागमः सावकाशः मुमागमः भवितुम् अर्हति। केन? श्येनतिलस्य पाते ञि। तर्हि श्येनशब्दः अस्ति, तस्मात् परतः पातशब्दः अस्ति, स च घयन्तः अस्ति, अतः श्येनशब्दस्य मुमागमः। अतः मुमः मित्वात् श्येन इत्यस्य अन्तावयवत्वेन उपस्थितिः भवति। अतः श्येन म पात मकारस्य अनुस्वारः मोनुस्वारः इत्यनेन अनुस्वारस्य ये परसवर्णः वापदान्तस्य इत्यनेन विकल्पेन तत्र मकारः अपि भवितुम् अर्हति। परन्तु मूले तु अत्र मकारयुक्तं परसवर्णयुक्तमेव उदाहरणं दत्तं। तत्र श्यैनं पात इति। तर्हि श्यैनं पात इति एतावता सिद्धम्, एतावता लब्धं। सम्यक्। अग्रे कथयति व्याख्याता किं कथयन्नस्ति तत् पश्यामः। यद्यपि पातशब्दः एव घयन्तः एवं खलु, तथापि कृतग्रहणपरिभाषया श्येनपातशब्दस्यापि ग्रहणं बोध्यम् एवं खलु। कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् एवं खलु। तर्हि अत्र कारकपूर्वपदत्वं वर्तते। कस्य? पातशब्दस्य। तच्च कारकं किं वर्तते? पूर्वं श्येन इति शब्दः यः वर्तते तस्य कारकत्वं वर्तते। अतः कारकपूर्वस्यापि ग्रहणात् श्येनपातशब्दः अत्र गृहीतः भवति। अतः तत्र नाम कथयति श्येनस्य पातः इति कृद्योगषष्ठ्या समासः इति।
श्येनस्य पातः इत्यत्र कृद्योगषष्ठी वर्तते इति कर्तृकर्मणोः कृति इति। तर्हि नाम श्येनः अत्र कर्मरूपः, तस्मिन् कर्मणि अत्र कर्तृकर्मणोः कृति इत्यनेन षष्ठीविभक्तिः अस्ति। तच्च विधानम् अस्माभिः विभक्त्यर्थप्रकरणे पठितं। ततः समासः इत्युच्यते। षष्ठीसमासो भवति इति, एवं खलु। ततः श्येनपात इति शब्दः सिद्धः भवति, तदेव कथयति। तथा च श्येनपातशब्दस्य आदिवृद्धिः इति। सा तु अस्माभिः कृता एव, श्यैनपात, तदनन्तरम् उमागमोऽपि कर्तव्यः। श्यैनं पात, तदनन्तरं श्यैनं पात इति ञप्रत्ययान्तः शब्दः एषः भवति। अतः श्यैनं पात इत्यस्मात् शब्दात् तत्र अदन्तत्वात् टाप् प्रत्ययः विधातव्यः। टापि सति तत्र श्यैनं पात आ, ततः तकारोत्तरवर्तीयः अकारः तस्य लोपः। श्यैनं पात् आ, श्यैनं पात, तदनन्तरं तत्र सुप्रत्ययः हल्ङ्यादिना सोर्लोपे सति श्यैनं पात इति रूपं सिद्ध्यति। कोऽर्थः नाम एषा तादृशी मृगया वर्तते यस्यां मृगयायां तत्र श्येनाख्यस्य पक्षिणः पातः क्रियते, यस्य तत्र मृगया क्रियमाणा भवति तस्य उपरि। अतः यतोहि सः किञ्चित् बृहदाकारकः पक्षिविशेषः भवति, अतः तत्र अपि च तस्य प्रशिक्षणं यदि क्रियते तर्हि सः पक्षी यथा स्वामी वदति तथा आचरति। अतः तादृशानां पातः यस्यां मृगयायां पक्षिणां श्येनाख्यानां क्रियते, तादृशी एषा मृगया तत्र श्यैनं पाता मृगया इत्युच्यते। ततः इति तु अस्माभिः नाम श्येन शब्दात् पातशब्दे परतः ञप्रत्ययस्य उदाहरणं दृष्टं, मुमागमस्य च उदाहरणं दृष्टम्। इदानीं तिलशब्दात् पातशब्दे परतः ञप्रत्ययस्य मुमागमस्य च उदाहरणं द्रष्टव्यं। सम्यक्। विधिद्वयस्य उदाहरणम् अत्र दृश्यमानमस्ति अस्माभिः। अत्र मुमागमविधेः अपि च सास्यां क्रिया, सा अस्यां क्रिया इत्यस्मिन् अर्थे गह्यन्तात् ञप्रत्ययस्य च तत्र विधानं, तद्धितविधानं च अस्माभिः पठ्यमानं वर्तते। समीचीनं। तत्र तर्हि अग्रिमम् उदाहरणं मूले दत्तं, किं पश्यन्तु। तिलपातः अस्यां वर्तते इति तैलं पाता स्वधा इति कथयति। स्वधा शब्दः व्याख्याता। स्वधा शब्दः स्त्रीलिङ्गः पितृक्रियायां वर्तते। नाम पितॄणां कर्म यदा क्रियते, पितृसम्बद्धा क्रिया यदा अस्माभिः क्रियते, एवं खलु। पितरः देवताः, अस्याः क्रियायाः सा क्रिया पित्र्या क्रिया। वायुवृदृढसो यत् इति सूत्रम् अस्माभिः पठितम् आसीत्। ऋङ्घ्रितः इत्यादिकं सर्वं तत्र दृष्टमासीत्। तर्हि तत्र उच्यते पितृक्रियायां वर्तते, नाम स्वधः शब्दः पितृक्रियायां प्रयुज्यते इति। कुतः? नाम स्वधः यै इत्यादि दर्शनात्। नाम अयं शब्दः स्त्रीलिङ्गः वर्तते, अव्ययं नास्ति इत्युच्यते। तर्हि कथयति स्वधः इत्यनेन क्रीडायाम् इति नानुवर्तते। किम् उक्तं? स्वधः इत्यनेन क्रीडायाम् इति नानुवर्तते इति सूचितं। नाम स्वधः इत्यस्य पाठनेन क्व तत्र उदाहरणे यः पाठः कृतः कः? तिलपातः अस्यां वर्तते इति तैलं पाता स्वधः। नाम मृगया कदाचित् क्रीडा भवितुम् अर्हति, परन्तु स्वधः तु क्रीडा न भवति। अतः उदाहरणे स्वधः इति कथनेन गतसूत्रात्, कस्मात् सूत्रात्? तदस्यां प्रहरणमिति क्रीडायां नः इत्यस्मात् सूत्रात् क्रीडायाम् इति नानुवर्तते इति। सम्यक् कथयति। तदस्यां, तद् नाम किं? तिलानां पातः अस्यां क्रियायां वर्तते। स
सा क्रिया तैलं पाता क्रिया इति नैव सा स्वधा यस्यां स्वधायां वर्तते सा स्वधा तैलं पाता स्वधा इति भवति नाम तत्र पितृक्रियार्थं तत्र स्वधा शब्दः प्रयुज्यते इति पूर्वमेव स्पष्टः कृतः अस्ति विषयः सम्यक् भवतु नाम तर्हि तत्र अग्रे उच्यते किं कथेन अस्ति व्याख्याता पश्यन्तु तदस्याम् इति प्रकृते पुनः अस्याम् इति ग्रहणात् नाम प्रकृते स्वधा इत्यनेन क्रीडायाम् इति नानुवर्तते इति खलु सूचितम् इति नाम इति ध्वनितं केन ग्रन्थकारेण तर्हि तत्र विनिगमकं किम् इति कथयति किं भट्टोजिदीक्षितः ग्रन्थकारः तथा कथयति चेत् सः तथा स्वधायुक्तम् उदाहरणं ददाति चेत् तद् अस्माभिः अङ्गीकर्तव्यमिति वा न तत्र विनिगमकं किं प्रमाणं किम् अतः तत्र युक्तिं दर्शयति तत्र नाम क्रीडायाम् इति नानुवर्तते तदर्थं स्वधा इति उदाहरणान्तरे प्रयुक्तं स्वधा तु क्रीडा न भवति मृगया कदाचित् क्रीडा स्यात् यद्यपि अत्र मृगयापि क्रीडात्वेन न स्वीकृता वर्तते सम्यक् तर्हि स्वधा इति यत् स्वीकृतं तेन गतसूत्रात् क्रीडायाम् इति नानुवर्तते इत्यत्र युक्तिः अस्ति सा युक्तिः का सा अत्र उच्यमाना वर्तते का पश्यन्तु तदस्याम् इति प्रकृते पुनः अस्याम् इति ग्रहणात् नाम गतसूत्रमस्ति खलु तदस्यां प्रहरणमिति क्रीडायां णः नाम तत्र तदस्याम् इति अस्ति एव खलु ततः एव अस्याम् इति ततः एव प्रकृतेपि स्वीकर्तुं शक्यते खलु तस्य एव अनुवर्तनम् अत्र भवितुम् अर्हति खलु परन्तु तथा न कृतं तत्र अस्याम् अस्ति चेदपि एतस्मिन् सूत्रे अस्याम् इति पुनः पठितं सास्याम् अन्यथा सूत्रं तत्र सा क्रियेति ञः घयः सा क्रियेति ञः इत्येव पठति स्म परन्तु सूत्रं कथं पठितवान् घयः सास्यां क्रियेति ञः इत्येवं रीत्या सूत्रं सः पठितवान् तेन किं ज्ञायते तेन ज्ञायते यत् प्रकृते क्रीडायाम् इति अर्थः अथवा क्रीडायाम् इति पदस्य अनुवर्तनं प्रकृते न भवति इत्यर्थः समीचीनम् इति तत्र कश्चन सैद्धान्तिकः विशेषः समीचीनं भवतु तर्हि उदाहरणं किं तैलं पाता स्वधा विग्रहः कथं तिलपातः अस्यां वर्तते तैलं पाता स्वधा तिलानां पातः तिलपातः एवं खलु तर्हि तिलपातशब्दात् तदेव तैलं पातः अस्यां स्वधायाम् इति इत्यस्मिन् अर्थे घयः सास्यां क्रियति ञः इत्यनेन सूत्रेण ञ इति प्रत्ययः अतः तिलपात ञ आदिवृद्धिः तैलपात ञ अकारलोपः अर्थात् तकारोत्तरवर्तिनः अकारलोपः वर्तिनः अकारस्य लोपः अतः तैलपात् तैलपात मुमागमः केन श्येनतिलस्य पाते ङि पश्यन्तु तिलशब्दात् परतः पातशब्दः अस्ति स च ञप्रत्ययान्तः वर्तते अतः मुमागमः भवति कस्य तिलशब्दस्य अतः तिलं वस्तु आदिवृद्धेः पूर्वमेव मुमागमः कर्तव्यः स्यात् अन्यथा तैल इति शब्दे सति तत्र तिलशब्दाः न तिष्ठेत् इति कृत्वा मुमागमः न स्यात् अतः पूर्वमपि कर्तुं शक्यते आदिवृद्धेः प्रागपि ञप्रत्ययं विधाय मुमागमः कर्तव्यः अतः किं का स्थितिः जायते तिलं पात तिलम पात आदिवृद्धि तैलम पातः मकारस्य अनुस्वारः परसवर्णविधानं च कुर्मः तैलं पात इति तैलं पात इत्यस्मात् शब्दात् स्त्रीत्वविवक्षायाम् अदन्तत्वात् टा प्रत्ययः भवति अतः तैलं पाता इति रूपमपि तत्र सिद्धं भवति इत्यर्थः सम्यक् इति व्याख्यात्रा तु अस्य सूत्रस्य विशेषः यावान् आसीत् सः उपसंहृतः परन्तु मूले विषयः इतोपि अवशिष्टः वर्तते प्रत्युदाहरणम् अस्ति तत् प्रत्युदाहरणम् अस्माभिः द्रष्टव्यं वर्तते तत्र कथयति किं कथयति पश्यन्तु श्येनतिलस्य इति किं तथा खलु श्येनतिलस्य किं मुं
विषये वर्तते एषः विचारः न श्येनतिलस्य पाते न तिल इत्यस्मात् पातशब्दः यदा परतः भवति घयन्तः पातशब्दः ञप्रत्ययान्तः यदा परतः भवति इति खलु उक्तं तर्हि श्येनतिलस्य इति कुतः उक्तं यदि सूत्रम् एतावदेव उच्यते कथं पाते ञे तर्हि का आपत्तिः तर्हि आपत्तिः एषा यत् श्येनतिलभिन्नाः अथवा श्येनतिलशब्दौ वा स्तः तद्भिन्नाः वा शब्दाः स्युः तेषां सर्वेषामपि शब्दानां तत्र मुमागमः भविष्यति इत्यर्थः तेन पश्यन्तु अग्रे कथयति दण्डः पातः अस्यां तिथौ वर्तते सा दाण्डपाता तिथिः तत्रापि मुमागमः भविष्यति तर्हि यथा इदानीं पूर्वपदत्वेन श्येन वा तिल वा इत्येव स्वीकर्तव्यः इति नास्ति तत्र तु इदानीं यः कोऽपि भवितुमर्हति दण्डशब्दोऽपि भवितुमर्हति अतः दण्डशब्दस्य एव अत्र मुमागमः स्यात् तेन तत्र दाण्डं पाता इति अनिष्टम् उदाहरणं स्यात् दाण्डं पाता तिथिः इति तु उदाहरणं नापेक्षितं तत्र मुं नापेक्षितः अनिष्टं रूपं भविष्यति इत्यतः तत्र मुमा दाण्डं पाता इति अनिष्टतां न प्राप्नुयाम इति कृत्वा तत्र श्येनतिलशब्दयोः परिगणनं मुमागमविधायके शास्त्रे क्रियते तेन प्रकृते ञकारान्ते पातशब्दे परतः दण्डशब्दस्य मुमागमः न भवति अतः तत्र सामान्येन एतेन सूत्रेण केन घञस्सास्यां क्रियेति ञप्रत्यये सति आदिवृद्ध्यादिकं विधाय दाण्डपात इत्यस्मात् शब्दाट्टापि सति दाण्डपाता इति रूपं तत्र सिद्धं भवति इत्यर्थः सम्यक् इति एतावान् विशेषः तत्र नाम तदस्य घञस्सास्यां क्रियति इत्यस्मिन् सूत्रे अपि च श्येनतिलस्य पाते ञे इत्यस्मिन् सूत्रे च भवति सम्यक् इदानीं वयम् अग्रिमं सूत्रं पश्यामः अग्रिमं सूत्रं विशिष्टार्थकथनपरकं वर्तते ततः विशिष्टस्य कस्यचित् अर्थस्य अनुवर्तनम् अग्रिमेषु सूत्रेषु भविष्यति महान् एव विषयः अग्रिम अर्थसम्बद्धः अस्माभिः पठनीयः वर्तते सूत्रम् एवं भवति तादाधीते तद्वेद इति समीचीनं सूत्रे त्रीणि पदानि वर्तन्ते प्रथमं पदं तत् इति तत्र मूलशब्दः तद् इति दकारान्त सर्वनामशब्दः भवति तत् तत् द्विवचनस्य नाम द्वितीयाविभक्तेः एकवचनस्य रूपं भवति एवं खलु तत्ते तानि इति जानीमः एव वयम् अतः प्रकृते द्वितीया विभक्तिः भवति तत्र उच्यते तत् इति द्वितीयाविभक्तेः एकवचनं तदनन्तरम् अधीते इति क्रियापदं वर्तते अधि उपसर्गपूर्वक इङ् अध्ययने इति धातोः आत्मनेपदे तत्र अधीते इति क्रियापदं भवति इत्यर्थः सम्यक् तदनन्तरं तृतीयं पदं भवति तत् इति तत् इति तत्र द्वितीयाविभक्तेः एकवचनं भवति अत्रापि द्वितीयाविभक्तेः एकवचनमेव भवति तदनन्तरं वेद इति वेद इति क्रियापदं वर्तते विशिष्टं क्रियापदं वर्तते तस्य अर्थः भवति जानाति इति तत्क्रियापदविषये च वयं तिङन्ताधिकारप्रकरणे पठामः अतः वेद इति एका क्रिया वर्तते अथवा एकं क्रियापदं वर्तते जानाति इति तस्य अर्थः भवति सम्यक् प्रथमपुरुषस्य एकवचने वेद इत्यपि भवति तत्सर्वं वयम् अग्रे पठिष्यामः सद्यः वेद इति क्रियापदं यद् वर्तते तस्य अर्थं भवन्तः बुद्धौ स्थापयन्तु जानाति इति सम्यक्
किं किम् अनुवर्तते इति चेत् तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ये तावत् सर्वमपि प्रकृते अनुवृत्त्या लभ्यते। सम्यक्। इतोपि अत्र विशेषः यः वर्तते सूत्रार्थपरः व्याख्यागतश्च विशेषः, सः सर्वोऽपि अस्माभिः अग्रिमे पाठे पठिष्यते। तत्र अद्य तावत् अस्माभिः अस्य सूत्रस्य पदच्छेदः पदपरिचयः एव प्राप्तः वर्तते। अन्यस्तु सर्वविधोऽपि विशिष्टः अत्र द्रष्टव्यः वर्तते। तं विशेषं वयम् अग्रिमे पाठे द्रक्ष्यामः। एवञ्च सद्यः अत्रैव वयं पाठोपसंहरणं कुर्मः। एवञ्च तत्र तद्धितेषु रक्ताद्यर्थकप्रकरणस्यास्य 19 पाठः सम्पन्नतां गतः। एवञ्च मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रिमे पाठे एतं तदधीते तद्वेद इति सूत्रमादाय पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः।